Avinash, आरंभं Avinash, the one more link you have sent about the HTTP. नमो नमः मङ्गलाचरणं कुर्मः। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। गतकक्षायाम् अस्माभिः रघुवंश महाकाव्यस्य लेखकः कविकुलगुरु कालिदासः तस्य विषये तस्य जीवनचरित्रविषये किञ्चित् अस्माभिः अधीतं। ततः रघुवंशस्य मङ्गलाचरणं यद्वर्तते वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये, अस्य श्लोकस्य विषये किञ्चित् विचारः कृतः आसीत्। अद्य पुनः रघुवंशमहाकाव्यं पठामः। अस्मिन् महाकाव्ये प्रथमः राजा दिलीपः वर्तते। यदि दिलीपः प्रथमः राजा चेत् रघुवंशस्य रघुवंशम् इति नाम किमर्थं स्थापितम् इति प्रश्नः कदाचित् मनसि उदेति खलु। न उदेति चेत् अधुना एवम् अस्ति प्रश्नः। यदि दिलीपः एव प्रथमः राजा चेत् रघु इत्यस्य नाम रघुवंशस्य कृते किमर्थं दीयते इति चेत् अग्रे गत्वा भवन्तः पठिष्यन्ति। यद्यपि दिलीपः महान् राजा किन्तु दिलीपात् रघु ततोपि महान् आसीत् इति कृत्वा अस्य कार्यस्य काव्यस्य नाम प्रदत्तमस्ति रघुवंशम् इति। तदेकं रघुवंशस्य प्रथमं श्लोकं यदासीत् तस्य पुनः एकवारं चिन्तनं कृत्वा वयम् अग्रे सरामः। प्रथमः श्लोकः अस्ति वागर्थाविव सम्पृक्तौ। तस्य एकवारं पुनः प्रदर्शनं करोमि। कालिदासस्य विषये भवन्तः जानन्ति एव इति कृत्वा पुनः पुनः तस्मिन् विषये अहं न वक्तुम् इच्छामि। कालिदासविषये एव उच्यते चेत् अग्रे एव कक्षा न भविष्यति, अग्रे न प्रचलिष्यति। कक्षा अग्रे सारणीया नाम प्रकरणम् अग्रे नेतव्यम्। अद्य किं किं पठिष्यामः प्रस्तावना तु तस्मिन् दिने एव पठिता। मङ्गलाचरणं किञ्चित् पुनः पठामः। ततः उपोद्घातः वर्तते। कवि कालिदासः कथं स्व अहङ्कारं परिहरति, ततः रघुवंशीय राज्ञां वर्णनं सः कथं करोति तस्मिन् विषये किञ्चित् अद्य स्पृशामः, किञ्चित् भागं स्पृशामः। अस्तु, प्रथमः श्लोकः अस्ति वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये। तस्य अन्वयः एवं वर्तते वाक्च अर्थश्च वागर्थौ इति। वाक्च अर्थश्च वागर्थौ, वागर्थौ इव सम्पृक्तौ, सम्पृक्तौ संलग्नौ। भवन्तः यदा कदापि श्लोकं पश्यन्ति, नूतनानि पदानि पश्यन्ति, तदा किं कुर्वन्तु, तदा वाक् इत्यस्य अपरः शब्दः कः भवितुम् अर्हति तस्य अन्वेषणं कुर्मः। वाक् इत्यस्य कृते वाणी इति एकः शब्दः। अर्थः, अर्थः मीनिङ्ग्, तस्य कृते अपरः शब्दः अन्वेष्टव्यः। तथैव सम्पृक्तौ, सम्पृक्तौ इत्यस्य कः अर्थः संलग्नौ इति। जगतः पितरौ, अस्य कृते कः शब्दः भवितुम् अर्हति जगतः लोकस्य। पितरौ माता च पिता च पितरौ इति। अयम् एकः। पार्वती परमेश्वरौ, तस्य कृते रमा ईश्वरौ इति अपि वक्तुं शक्यते। अथवा पार्वती इत्यस्य अपरः शब्दः नाट् रमा, क्षम्यताम्, उमा, उमा महेश्वरौ इति वक्तुं शक्यते। किमर्थं वन्दे?
वागर्थ प्रतिपत्तये, प्रतिपत्ति इत्यस्य ज्ञानम इति अर्थः। प्रतिपत्ति इत्यस्य प्राप्तिः ज्ञानम इति अर्थः भवति। किमर्थम् अहं वन्दे? वागर्थ प्रतिपत्तये, वाक् नाम वाचः ज्ञानं भवेत् तथा अर्थस्य अपि ज्ञानं भवेत् इति कृत्वा अहं पार्वती परमेश्वरौ वन्दे इति अर्थः। प्रतिपदम् मया उक्तम्, अधुना पुनः भवन्तः क्रमेण स्थापयन्तु। अहं वन्दे, अहं पार्वती परमेश्वरौ वन्दे। I bow down to Parvati and Parameshwar. Who are they? Jagatah Pitarau. They both are Jagatah Pitarau, parents. And how they are? Vagarthau iva sampruktau. They are like Vak and Artha. They are always together, like Vak and Artha. जैसे वाक, वाणी और अर्थ सदा एक साथ रहते हैं, वैसे भगवान शिव और पार्वती ये हमेशा एक साथ रहते हैं। ऐसे भगवान शिव जी को और पार्वती मैया को, जो जगत के पिता है, उनको मैं प्रणाम करता हूँ। क्यों करता हूँ? वागर्थ प्रतिपत्तये, वागस्य वाक् वाचः ज्ञानार्थम, वाणी का ज्ञान होने के लिए, अर्थस्य ज्ञानार्थम, ज्ञानाय अहम वंदे। ठीक है, इतना ये श्लोक था। उसमें भी पार्वती परमेश्वर इस शब्द के ऊपर थोड़ा सा और ज्यादा हमने ध्यान दिया था। पार्वती परमेश्वरौ, अत्र इतरेतर द्वंद्व समासः अस्ति, पार्वती च परमेश्वरश्च इति कृत्वा। तत्र माता च पिता च इति एकशेष समासं कृत्वा पितरौ इति अवशिष्यते। समासः द्वेधा विभक्तुं शक्यते। माता च पिता च पितरौ, पितरौ एव अवशिष्यते। पितरौ इतना पद ही अवशिष्ट रहता है यदि आप समास करते हो तो। माता जो पद है वो निकाल दिया जाता है। ओनली पितरौ इतना कह देने से माता भी इंक्लूड हो गई और पिता भी इंक्लूड हो गया, पितरौ इतना कह देने से। तो अर्थ, पहला अर्थ आया पार्वती परमेश्वर। बट देयर माइट बी सम अदर कमेंटेटर्स, दे कुड आस्क लाइक पिता च पितरौ इति अपि समास कर्तुं शक्यते खलु? शक्यते। दो पिता भी हो सकते हैं जगत के। कैसे? भगवान विष्णु और भगवान शिव हो सकते हैं कि नहीं? हो सकते, बिल्कुल हो सकते हैं। तो वैसे अर्थ मन में रख करके कैसे समास कर सकते हम? तो बोलते हैं पार्वती प रमेश्वरौ अथवा पार्वती पह रमेश्वरः इति पार्वती परमेश्वरौ। पार्वतीं पाति इति पार्वती पह, रमायाः ईश्वरः रमेश्वरः। पार्वती पह कः? भगवान शिवः। रमेश्वरः, रमायाः ईश्वरः कः? भगवान विष्णुः। इति कृत्वा तत्र उभयत्र अर्थ कर्तुं शक्यते। पार्वतीपः नाम भगवान शिवः, एकः पिता, अपरः पिता अस्ति भगवान विष्णुः। पितरौ वन्दे नाम शिवं विष्णुञ्च वन्दे इति अर्थः। अयं द्वितीयः। तथा च इतोपि एकः अर्थः, पार्वती परः मेश्वरः। पार्वती परः मेश्वरः। now let's see another vigraha vakyam. पार्वती परः यस्य कृते, पार्वती एव परः, पार्वती एव श्रेष्ठा यस्य कृते, सह भगवान शिवः। पार्वती के बिना जिनके लाइफ कुछ नहीं है ना। शिवो शक्त्या युक्तः यदा भवति, शक्ति के बिना कुछ नहीं भगवान, ऐसे बोलते हैं। सो पार्वती परः, पार्वती एव परा यस्य कृते, सह भगवान शिवः एकः पिता।
द्वितीयः पिता कः? मेश्वरः। मेश्वरः नाम किम्? अत्र मा इति स्वीकर्तव्यं। मा इत्यस्य कः अर्थः? मा इत्यस्य रमा, लक्ष्मी, रमा. There is a ma word used for Lakshmi. In Amarkosha I had shown here. See, Lakshmi, Padma, Laya, Padma. तत्र पद्या इति अभूतः, पद्मा इति भवेत्. लक्ष्मी, पद्मा, लया, पद्मा, कमला, श्रीहरिप्रिया, इंदिरा, लोकमाता, मा, क्षीराब्धितनया रमा. तत्र मा इति शब्देन लक्ष्मी इति अर्थः स्वीकर्तव्यः. लक्ष्म्याः ईश्वरः लक्ष्मेश्वरः. तत्र विसर्गः अस्ति खलु. लक्ष्मीश्वरः. तत्र मा प्लस ईश्वरः, इट विल बिकम मेश्वरः. मा प्लस ईश्वर बिकम्स मेश्वर. ओके, सो षष्ठी तत्पुरुष कुर्मश्चेत् मायाः ईश्वरः मेश्वरः इति तृतीयः अर्थः. लब्धः अर्थः स्पष्टमस्ति खलु. अस्तु, अग्रे सरामि. अधुना प्रथमः श्लोकः स्पष्टः. अग्रिमः श्लोकः. अधुना सम्प्रति कविः स्वाहङ्कारं परिहरति. अधुना स्वस्य मतिविषये किञ्चित् वदति. क्व सूर्यप्रभो वंशः क्वचाल्पविषया मतिः तितीर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम्. यदि प्रश्नः अस्ति चेत् प्रष्टव्यः, अन्यथा म्यूट् भव्यम्. जी. क्व क्व नाम कुत्र इति अर्थः तस्य भवति. क्व सूर्यप्रभवो वंशः. कुत्र सूर्यप्रभवः वंशः? कुत्र मम अल्पविषया मतिः. राइट. तितीर्षुः दुस्तरं मोहात् उडुपेनास्मि सागरम्. अस्य अन्वयं पश्यन्तु. सरलम् अस्ति, बहु सरलम् अस्ति. अधिकः तत्र आयासः न कर्तव्यार्थार्थं. क्व सूर्यप्रभवो वंशः. Where is that dynasty which is sprung from sun, or who sun is the cause of that dynasty? Cause in the sense a root in this dynasty. And where is my alpa vishaya mati? Means there is no comparison between Raghuvamsh and my intellect. That's how he wants to explain. But still, I have taken this job to explain Raghuvamsham. And how I have taken Mohat, due to ignorance of myself or my intellect. Mohat. And what I am going to do? Sagaram titirshuhu asmi. Aham sagaram titirshuhu asmi. Kidrusham sagaram? Dustaram sagaram. That which is most difficult. That difficult sagaram, that difficult ocean, I am going to cross over. And by what sadhanam? What means? Udupena. Not by nauka. Nauka, when we use nauka shabda, nauka means it is more than like more than bus, I guess, na, in size, nauka. But here he says udupena. Udupi means that raft where only 1 or 2 person can sit. That's it. And through that I wish to cross over this ocean. So how difficult it is going to be? Obviously it is going to be very difficult. But still I have taken the job of describing Raghuvamsha. That's how he explains. Now let's see Mallinatha, how he explains. Okay. Surya Prabhavah अस्य कथम अर्थः कर्तव्यः इति चेत् वदन्ति प्रभवति अस्मात् इति
प्रभवः। प्रभव इति शब्दस्य कः अर्थः? यस्मात् प्रभवति सः प्रभवः means what? कारणं, that which is cause, that which is root. Now who is root? उच्यते सूर्यः प्रभवः। सूर्यः कारणं यस्य वंशस्य, सः वंशः सूर्यवंशः। सूर्य प्रभवः वंशः मतलब जिस वंश का मेन रूट कौन है? तो सूर्य है, ऐसा अर्थ यहाँ करना है। प्रभवः मतलब रूट, कॉज ऑफ दिस वंश। ओके, व्हाट अबाउट अल्प विषयामति? उच्यते अल्पः विषयः ज्ञेयः अर्थः यस्याः सा मे मतिः प्रज्ञा। सी मतिः इत्यस्य अर्थः प्रज्ञा इति कुर्मः। यस्याः प्रज्ञायाः विषयः बहु अल्पः अस्ति, लघु अस्ति, तादृशी प्रज्ञा, तादृशी मतिः, तया प्रज्ञया अहं महत् सूर्यप्रभवं वंशम् अहं वर्णयितुम् इच्छामि। तत् कीदृशं भविष्यति? मोहवत् एव भविष्यति। यथा मोहात् कश्चन व्यक्तिः उडुपेन सागरं तितीर्षुः भवति, तादृशः एव मम गतिः भविष्यति इति अर्थः। अस्तु, अत्र क्व इति शब्दः प्रयुक्तः। क्व इत्यस्य कुत्र इति अर्थः भवति। द्वौ क्व शब्दौ महदन्तरं सूचयतः। Why they have used twice kwa to show there is a big gap in between my mati and Raghuvamsha. Means I cannot. That's how Mallinatha said Suryavamsham akalayitum na shaknomi iti artha svikartavya. Means I cannot understand Suryavamsha. Why? Because it is big dynasty. I cannot go one by one through my intellect, because my intellect is alpa vishayaki. That's how he has explained. Okay, then other part, udupena udupam tu plavah kolah. कोलः इति प्रसिद्धः शब्द पश्यन्तु, कोंकणी भाषायामपि कोलः इति कृत्वा उपयोजयन्ति। अथवा चर्मावनद्धेन पानपात्रेण, अत्र चर्मेण आवृद्धं भवति, तत्र तस्य चर्मस्य किं भवति, आवरणं तस्य उपरि भवति इति अर्थः। एतावता पर्याप्तम्। अग्रे सरामः। अग्रे इतोपि समीचीनः श्लोकः। मन्दः कवियशः प्रार्थी गमिष्यामुपहास्यताम् प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः। कविः वदति अहं मन्दः अस्मि। मन्दः, अहं कालिदासः मन्दः। कालिदासः मन्दः अस्ति वा इति चिन्तनीयम्। तथा कदापि न भवति। कविवर यदा कश्चन व्यक्ति बृहत् काव्यानि रचयति, तथापि सः स्वं मन्दं कथयति। सः वस्तुतः मन्दः भवति वा? न भवति। किन्तु तस्य तन्महानता, यदा भवन्तः किमपि कार्यं पश्यन्तु, गतवारं मया ज्ञानेश्वर महाराजस्य उदाहरणं दत्तम्। अस्मिन् समये अहं तोटकाचार्यं भवन्तः जानन्ति। आचार्यं तं पश्यन्तु, यदि तोटक इत्यस्य अग्रे आचार्यम् इति पदं स्थापयामः, नाम सः तु मूर्खः तु नास्ति। किन्तु सः एव आचार्य यदा अपरम् आचार्यं नाम भगवत्पूज्यपादं वर्णयति, तदा सः किं लिखति जानन्ति वा? सः वदति विदिता न मया विशदैककला
हे आचार्य, हे शंकर, मया एकापि कला विशदा न विदिता, न विदिता, न अवगता, न अधिता। मैंने एक भी ऐसी विद्या पूरी तरह से अवगत नहीं की। आई हैवंट स्टडीड एनी विद्या, but I want to serve you. How shall I serve? I don't have anything. No vidya I have, not dhanam also. न च किंचन कांचनमस्ति गुरो। हे गुरो, न किंचन कांचनम अस्ति, मम सकाशे कांचनमपि नास्ति, नाम धनमपि नास्ति टू सर्व यू। I don't have even wealth. So what to do? I have nothing to do. द्रुतमेव विदेहि कृपां सहजाम। But O Acharya, you are Paramakarunika Guru. That's how Drutam eva, without delaying, Krupam Videhi. Please do Krupa on me. Bless me. That's how he says. And Bhava Shankara Deshika me Sharanam. हे शंकर, मे शरणम भव, मे आश्रय स्थानम भव इति अर्थ। I take shelter in you, please bless me. That's how Acharya says. And he says in first line, Viditanamaya Vishadaika Kala. I haven't studied any Kala. See, that's how Kavi or Vidwan or Pandit Lok, they described themselves. So Mandaha, even though he is saying Mandaha, but he next word he uses, Kavi Yashah Prarthi Asmi. Even though I am Manda, but I want that fame of other Kavis. Prarthi, Arthi. I am desirous of getting fame, name and fame. And because of this, because I am Manda, but I still was name and fame, that's how upahasyatam gamishyami. Kadachit अन्ये जनाः मम उपरि हासं कुर्युः, ते मम मह्यम अथवा माम हसेयुः. They will laugh at me. Why? Because I am Manda. And still I am wanting Kavi Yasha. How it is going to be? He says, Pranshulabbe phale lobhat udbahuhu iva vamanah. Means what? यदि फलम उपरि वर्तते, फल किंचित उपरि वर्तते, यह उन्नतः व्यक्तिः भवति, सः सरलतया सहजतया तत्फलं निष्काशयितुम् अथवा त्रोटयितुं पारयति। किन्तु एक कश्चन वामनः व्यक्तिः तत्र गच्छति, तत्फलम् इच्छति, फल प्राप्त्यर्थं हस्त उपरि कृत्वापि तत्फलं तु तस्य कृते न लभते। यदा सः हस्तम् उन्नयति तदा सः उपहास्यतां प्राप्नोति। तथैव मम स्थितिः भविष्यति। अन्ये कवयः प्रांशु नाम उन्नताः, ते उन्नताः, अहं तु लघु कवि अस्मि, वामनः इव अस्मि इति कृत्वा, यथा उन्नत व्यक्ति सहजतया किमपि कार्यं करोति, किन्तु वामन व्यक्तिः तत्फल प्राप्त्यर्थम् अधिकसायासेन अपि तत्फल प्राप्ति तेन न भवति। कदाचित् भविष्यति, किन्तु महान् कष्टः, तत्र उपहास्यतां सह गमिष्यति, किन्तु मम स्थितिः तस्य वामनः इव भवति इति कवि प्रतिपादयति। इसका संक्षिप्त में तात्पर्य ऐसा है, प्रांशुलभ्य नाम जो व्यक्ति उन्नत है, ऊंचा व्यक्ति है, उसको फल जो प्राप्त होने वाला है, वो प्राप्त होने वाला फल वामन व्यक्ति को सहजता से प्राप्त नहीं होता। यदि वो अपने फल प्राप्ति के लिए हाथ उठाता है तो वो हाथ उठाना उसके लिए हास्यास्पद हो जाता है, बाकी लोग उसके ऊपर हास करते हैं। वैसे ही मेरी स्थिति हो गई है।
कवि कालिदास वैसे बोल रहे हैं क्योंकि मैं मंद हूँ और बाकी लोगों की जो फेम है, नेम है, वो मैं प्राप्त करना चाहता हूँ ना, इसलिए मैं उपहास्यताम गमिष्यामि, मैं उपहास को प्राप्त होऊंगा, ऐसे करके कवि ने यहाँ डिस्क्राइब किया। यहाँ कुछ प्रश्न है तो पूछिएगा। मैं मल्लीनाथ जी का कुछ रेफरेंस आपको देता हूँ, ठीक है। किंच मंदः, मंदः इत्यस्य कृते अपरः शब्दकः मूढः। अयं मूढः शब्दः कुतः आनीतः उच्यते अमरकोशात्। मूढ अल्पपटुः निर्भाग्या मंदाः, बहुवचनं सर्वत्र प्रयुक्तम् इति कृत्वा मूढः मूढाः अल्पपटवः निर्भाग्याः मंदाः इति तत्र उपयोक्तुं शक्यते। ओके, अहं मंदः अस्मि तथापि कवियशः प्रार्थी। अधुना कवियशः किं भवति? उच्यते कवीनां यशः काव्यनिर्माणेन जातं तत् प्रार्थनाशी, तत्र अत्र रफारः मिस् वर्तते, प्रार्थनाशीलः एवं अर्थना अत्र भवेत्, किन्तु तत्र नास्ति, पुस्तके एव नास्ति, किं करोमि। प्रार्थनाशीलः अहं, किं भवति कवेः यशः? भवन्तः जानन्ति एव इति कृत्वा त्यजामि अहम्। प्रांशुना उन्नतपुरुषेण, तृतीया विभक्ति, प्रांशुलभ्य इत्यस्य विग्रहं कुर्मश्चेत् प्रांशुना इति तृतीया विभक्ति एकवचनं। प्रांशुना इत्यस्य कः अर्थः? उन्नतपुरुषेण, उन्नतपुरुषेण लभ्ये प्राप्ये फले, फलविषये लोभात् उद्बाहु, उद्बाहु फलग्रहणाय उच्छ्रितहस्तः इति। उच्छ्रितहस्तः कः? वामनः। वामनः इत्यस्य कः अर्थः? खर्वः। खर्वः नाम किम? ह्रस्वः, छोटा सा, है ना। तो तीन शब्द आपको मिल गए। वामन मतलब क्या? खर्वः। खर्वः नाम ह्रस्वः इति अर्थः। खर्वो ह्रस्वश्च वामनः इति अमरः। ओके। उपहास्यताम् इत्यस्य कः अर्थः? उपहास विषयताम्। उपहास नाम हास्यास्पदम भविष्यामि इत्यर्थ, ठीक है। गमिष्यामि, प्राप्स्यामि, डन। अत्र नास्ति संशय, अग्रे सरामि। प्रश्नाः सन्ति चेत् प्रष्टव्या, नो चेत् अग्रे सरामि। I'm sorry, I have a question regarding the previous shloka. जी। Hasyatam, is it like a Shashti vibhakti or what is that? Hasyatam. द्वितीया आकारांत शब्द रमा, उपहास्यता, तस्य द्वितीया, तस्य पदस्य द्वितीयां कुर्मश्चेत् उपहास्यतां गमिष्यामि, उपहास्यतां गमिष्यामि, उपहास्यतां प्राप्स्यामि इति अर्थः। Thank you. Now you were saying that Surya Prabho Vansha, where is that dynasty? Where is my Alpamati? Then why are you trying to describe that Kavi Vansha, Raghu Vansha? He says, Athava Kritavagdvare Vamshesmin Purvasuribihi Mano Vajrasamutkirne सूत्रस्य वास्ति मे गतिः। मे गतिः सूत्रस्य इव अस्ति इति अर्थः। उच्यते अथवा कृत वाग्द्वारे, कृतं वाग्द्वारं,
अस्मिन् वंशे पूर्वसूरिभिः कृत्वाग्द्वारे अथवा द्वारं कृतमस्ति. To enter in this dynasty, to describe this dynasty, पूर्वसूरिभिः, पूर्वसूरि पूर्वकविभिः, वाल्मीकि आदिभिः कविभिः द्वारं कृतमस्ति. They have already made a dwaram, door, to enter into Raghuvamsha, because they have written Ramayanam. Kalidas ji has written, Valmiki ji has written Ramayanam. Based on that Ramayanam, I am going to describe all Rajalok. Right? That's how he says, Asmin Vamshe Purvasuribihi Valmiki Adibhi Kavibihi Asmin Vamshe Krita Vagdvare. अस्मिन् वंशे तैः द्वारं कृतं वर्तते. कृतं वाग्द्वारम् इति. तत्र मे गतिः सूत्रस्यैव अस्ति. कीदृशस्य सूत्रस्यैव उच्यते? वज्रसमुत्कीर्णे मनौ सूत्रस्य इव. Now what is this upama? If there is a what is that called, hole, to put sutram in the sense thread, in that mani, there should be a short hole. If there is a hole already made, then to put that thread becomes very simple. So that's how Kavi says, Valmiki etc. poets, they have already made a dwaram, that hole, and then I am going to write about Raghuvamsha. So it is going to be very simple job for me, because there is already Vajra Samutkirane Manu. Money is very hard. It becomes very difficult to make whole. But it is already done by Valmiki etc. That's how that work is going to be very simple for me. I just have to put thread. That's it. That's how he says, Mani Vajra Samutkirane Manu Sutrasya iva me gatihi asti. If there is a hole in that mani, sutra goes very easily. In the same way, me gatihi asti. Okay? We'll see commentary. Athava Pakshantare, in another words, he says Purvaihi, Purvasuribihi, that padam is being elaborated. Purvaihi nama, Purvaihi Suribihi, Kavibihi, Valmikadibihi, iti artha. Purvasuribihi, Valmikadibihi. Krita Vagdvare, asya padasya kaha artha? Kritam रामायणादि प्रबंध रूपा या वाक सा एव द्वारम, that itself is a door, द्वारम नाम प्रवेशः यस्य तस्मिन्. Then अस्मिन् सूर्य प्रभवे वंशे कुले, same Asmin Surya Prabhave Vamshe, another word they have put just Kule, that's it. Then what? Janmanaika Lakshana Santhanah Vamshaha. Vamsha means what? Janmana Eka Lakshana Santanah. In where Ekaika Lakshanaha Santanah Bhavati, that is called Vamsha. Next, Vajrena मणिवेद सूचक न मणिवेधक सूची विशेषेण. Okay, now manau, mani means ratnam. In that ratnam, if we want to make whole, there should be a strong needle. Here for strongness,
they have used the word vajra. Vajra iva strong, vajra samanam yat strong bhavati. वज्रेण मणिवेधक सूचि ही, जिसके द्वारा होल किया जाता है ऐसी सूची जो स्ट्रांग होनी चाहिए वज्र की जैसे. ओके. वज्रम टू अस्त्री कुलीश शस्त्रयो हो. वज्र के लिए उन्होंने कुलीश शस्त्र ऐसे शब्द दिए. मणिवेधे रत्नभेदे इति केशव. ओके. नाउ नेक्स्ट वन समुत्कीर्णे. इसके लिए वो बोल रहे हैं समुत्कीर्णे मतलब विद्धे. उत्कीर्णम करना मतलब होल बनाना. विद्धे जिसमें ऑलरेडी होल बन चुका है उसको बोलते हैं समुत्कीर्णे. विद्धे मनौ रत्ने सूत्रस्य इव में मम गतिः संचारः अस्ति. जैसे सूत्र बड़े इजीली उस होल में प्रवेश कर जाता है, वैसे मेरी भी गति रघुवंश में उतनी ही इजी होने वाली है. क्यों? जैसे सूत्र में ऑलरेडी होल है, किसने किया पता नहीं, लेकिन यहाँ रघु डायनेस्टी का मुझे वर्णन करना है तो वाल्मीकि आदि कवियों ने ऑलरेडी वहां द्वार बना के रखा है, होल बना के रखा है प्रवेश करने के लिए. उन्होंने रामायण की रचना करके रखी है, इसलिए मुझे सिंपल जाने वाला है, इतना अभिप्राय. वर्णनीय रघुवंशे मम वाक् प्रसरः अस्ति इति अर्थः. मतलब जो वर्णनीय विषय है रघुवंश, वो उसमें मेरी वाणी सहजता से प्रवेश कर जाएगी, इतना तात्पर्य है. इतना परफेक्ट. आगे चलूं. एक टॉपिक यहाँ कवर हुआ. अभी तक कवि जी ने क्या कहा? रघुवंशे he has done मंगलाचरणम. Then he said about his mati, that where is Raghuvamsha, where I am, etc., etc. And if I do something, it is going to be upahasyatam. And in third shloka he said that mandah ham mandah asmi kintu kavi yashah prarthi asmi. I want that name and fame. That's how it is going to be. Upahasyatam gamishyami. I am going to be the subject of laughing. But still I am going to try. Why? Because all other Kavis, Valmiki, etc., they have tried their best, and because of their efforts, it is going to be simple job for me. Like a mani samutkirne, vajra samutkirne manau sutrasaiva me gatihi asti iti. Up to this he has described regarding himself. Now in coming shlokas, around 5th to 9th, I guess, he is going to describe some kings. So we will see that also after this meeting, in next meeting. Same link we are going to use. Okay.